चतुर्विध पुरुषार्थ सिद्ध्यर्थम तत्र चतुर्विध पुरुषार्थानां सिद्ध्यर्थम एव धर्मार्थ काम मोक्षाणां तत्र भवति। तो योषिदादीनां वशीकारः काम पुरुषार्थस्य काम पुरुषार्थे अंतर्भूतः। अदैव अत्र स्त्रीवश्यम् आकर्षणादि प्रसंगः अपि उक्तम्। कर्णेन्द्रिय धातुद्वय वर्णैरंगमपास्य मंत्रपदैः द्वयुत जपा अवधिरेव द्विसहस्रायुतश्च सर्वेभ्यां सर्वैरन्नाभ्याम् ग्लामाश्रमादियुतैरक्षैरंगानि वैष्णवे पीठे पूजा क्रियते और पृथिव्यादि बलाक्यादि इंद्र वज्रादिभिर आवरण पूजा। तत्र इंद्रादि दिक्पालानाम् अनेन मंत्रेण पूजनं क्रियते। अन्नाधिपति मंत्रः अस्य पूर्वम् आसीत् सर्ववश्य मंत्रं राजमुखी मंत्रम् इदानीम् अन्नाधिपति मंत्रम्। अन्नाधिपत्रम् अन्नं मह्यमन्नं देहि अन्नाधिपतये मम इति उक्त्वा अन्नं प्रदापयेदिति वा इति च खद्वयांतो अन्नप्रदायको मंत्रः। अन्नं मही अत्र द्विप्रकारः पाठभेदः वर्तते। एकस्मिन् पाठभेदे अन्नं मही और मही अन्नम्। अत्र मूले तु अन्नं मह्यन्नं देहि अन्नाधिपतये मम यत्र ममान्नम् इति अत्र षष्ठी विभक्ति कस्मिंश्चित् अर्थविशेषे लगति। अन्नं मह्यन्नं मे देहि अन्नाधिपतये मम, ये मम षष्ठी चतुर्थ्यन्तं चतुर्थी अर्थे षष्ठी वर्तते। अन्नं मह्यन्नं मे देहि अन्नाधिपतये मम। तो ये अन्नं प्रदापय इति च मूल मंत्रम अन्नम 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 मह्यन्नं मे देहि अन्नं मह्यन्नं मे देहि अन्नाधिपतये मम अन्नं प्रदापयेति च ठः ठद्वयांतो अन्नप्रदायको मंत्रः। अनेन यत्किमपि तत्र रुद्र्यां यद्भवति मुदगाष्टमे कलवाष्टमे माशाष्टमे तिलाष्टमे मुदगाष्टमे ये किं वर्तते अष्टमे प्रियंगाष्टमे नवष्टमे नवष्टमी गोधूमाष्टमो कुराष्टमे प्रियंगवष्टमे श्यामाकाष्टमे तत्तु तत्सर्वं यज्ञेन कल्पन्ताम् इति अस्य पाठमात्रेणैव ते न कल्प्यन्ते। अतएव भगवतः परमेश्वरेण कलौ यतो हि वैदिकाः मन्त्राः कलौ न सिद्ध्यन्ति अतएव तेषां पर्यायत्वेन कलौ आगमिकाः मन्त्राः प्रणीताः। तो अस्य अन्नं मह्यन्नं देहि देहि अन्नाधिपतये मम अन्नं प्रदापय इति च तद्वयांतो अन्नप्रदायको मंत्रः। उपनिषदेषु यद्विहितं तत्र किं वर्तते उपनिषत्सु अन्नवानन्नादो भवति भाति च तपति यशसा श्रिया अन्नवान् य एवं विद्वान् अन्नवान् अन्नादो भवति। तो उपासनया अपि अन्नस्य उपस्थितिः तत्र न भवति। उपजीव्यात् अलाभे तु जीवन्मुक्ति सुखं कुतः। यदि उपजीव्ये वैकल्यं बुभुक्षिताः आत्मानं ब्रह्म एव इति सहस्रवारं किं न ब्रूयात् तस्य क्षुधाय उपशमः न भविष्यति। पुण्यवृत्तिः तु अन्नेनैव भोजनेनैव भवति। तो अत एव व्यवहारे अन्नस्य कृते अन्यत् कर्षणादिकं न कुर्यात्। जीवन्मुक्तः भगवत्या उपासकाः अन्नादि उत्पादनाय कर्षणादिकं न कुर्यात् और याचनादिकम् अपि न कुर्यात्। तर्ह्येव उक्तं शास्त्रेषु याचेन कञ्चन न कञ्चन वञ्चयामि सेवेन कञ्चन निरस्तसमस्तदैन्यं श्लक्षणं वसे मधुरमधुमि भजे वरस्त्री देवी हृदि स्फुरति मे कुलकामधेनु। ये कुलकामधेनु भगवती यस्य अंतःकरणे स्फुरति तसतु कृतकृत्यः भवति। कस्मैचित् किमपि न याचते। याचे न कंचन वञ्चयामि किंतेन किन्मपि फ्रॉड अपि न क्रियते। छलबलेन धनादि संकलनं न क्रियते। न कंचन वञ्चयामि सेवे न कंचन तत्र
नृपतयः आढ्यः येषां सेवया धनं प्राप्यते तच्च न क्रियते सेवेन कञ्चन निरस्तसमस्तदैन्यं धनादि अभावजन्यं यद् दैन्यं भवति तत् निरस्तं मम स भक्तः आत्मनः हृदये स्फुरन्त्याः देव्याः महिमानं उच्छ्रयन् एवं वदति सेवेन कञ्चन न कञ्चन वञ्चयामि सेवेन कञ्चन निरस्तसमस्तदैन्यः लक्षणं वसे एवं सत्यपि किमपि न करोमि न तु मया वेतनं वा दीयते न तु मया कश्चित् राज्ञां माढ्यानां प्रसादनं क्रियते परं तु मया तर्हि अपि अहं श्लक्षणं वसे अदे महार्घः और अतीव किं भवति सुवसनं श्रीविद्योपासकानां भगवत्याः उपासकानां भवति सुवसनं सुरभिगन्धानुलेपनम् एवं श्लक्षणं वसे मधुरवद्मि स्वादु हितयुक्त मधुम अश्नामि भजे वरस्त्रीम् और देवी हृदि स्फुरति मे कलक कुमक पुलकामधेनु एवं यहापि केवलम् अन्नं मयि अन्नं मे देयि अन्नादिपतये मम अन्नं प्रदापय स्वा अस्य मन्त्रस्य जपेनैव अन्नादीनां प्राप्तिर्भवति अस्य कृते कर्षणं याचनम् और जनवञ्चनादिकं नैव क्रियते अन्नादिपति मन्त्रं दर्शयति करणेन्द्रियरसधातु द्वयवर्णैरङ्गमस्य मन्त्रपादैः द्वैतजपावधि विंशतिसहस्र जपेन 2000 होमेन सर्पैः घृत अन्न इत्यादिभ्यः अनेन भवति अस्य साधनं दुग्धाब्धौ रूप्यौ अप्रावृत कनकमय द्वीपवर्यै सुराढ्यै अस्य दिव्याः ये अन्न अस्य नाम भवति अन्न अस्य अन्नाधिपति मन्त्रः अन्नपूर्णा मन्त्रस्य अग्रे अग्रे उल्लेखः भवति इदानीं केवलम् अन्नाधिपति मन्त्रः अन्नाधिपतस्य ध्यानं क्व क्रियते क्षीरसमुद्रे रूप्यप्रावृतकनकमयद्वीपवर्ये तत्र रूप्य एका परिखा वर्तते अस्य किं नाम रजतमयी परिखा वर्तते तस्य अभ्यन्तरे कनकमय द्वीपं वर्तते तस्य द्वीपे सुराढ्ये सर्वे देवताः तस्मिन् द्वीपे निवसन्ति तत्र कल्प उद्यानकाधौ कल्पवृक्षस्य अधस्तने छायायां मणिमय लसिते वित्तपस्याग्रभागे मणिमय लसिते वित्तपस्य अग्रभागे वित्तानं तत्र वितानं मणिमय वितानं वर्तते तस्य अधस्तात् तस्य अग्रे भूश्रियौ वाञ्छित अत्र अन्नद मंत्र यथा शैवाः स्मार्ताश्च अन्नपूर्णायाः आराधनां कुर्वन्ति तथैव वैष्णवैः अन्नाधिपति मन्त्रस्य आराधना क्रियते तो तत्र कल्पद्रुः कल्पद्रुमस्य उद्यानं तस्य अधस्तात् मणिमय वितानं तस्य वितानस्य अधस्तात् तस्य अग्रभागे उपरि भूश्रियौ श्रीदेवी भूदेवी इति आभ्याम् आलिङ्गिताः आभ्याम् वाञ्छित वसुनिचयं मन्त्रिणे संसृजन्त्यो यत् मन्त्रिणे एवम् अन्नाधिपति मन्त्रस्य जापकस्य कृते वाञ्छितं वसुनिचयं तस्य धनधान्यादिविभवं रचयन्ति मन्त्री संचिन्त्ययानो जपतु दिनमुखे एवं भगवतः अन्नाधिपतेर्ध्यानं कुर्वाणः मन्त्री दिनमुखे श्वः भूते कल्य उत्थाय चिन्तनं विधाय और संपदेन्दस्य मन्त्रम् अन्नद मन्त्रम् एनं मन्त्रं साधयेत् तो एतावता अन्नप्रद अन्नाधिपति मन्त्रस्य निरूपणं जातम् इदानीं अच्छा अस्य अन्नं मह्यन्नं देहि अन्नाधिपते मम अन्नं दापयत् खाद्वय इत्यनेन भूश्रियै इति ग्लौं बीजं श्रीं बीजं इत्यपि लिख्यते अन्नाधिपति मन्त्रस्य वैश्रवण ऋषिः वैश्रवणः भवति कुबेरः
अनुष्टुप्छन्दः भूश्रियौ देवते ग्लौं बीजं श्रीं शक्ति वन्य पूर्वोक्तस्य अन्नाधिपति मंत्रस्य अत्र कश्चित् ये वर्तते अस्य अपरः पर्यायः वर्तते। अन्नाधिपति मंत्रं दर्शयति तत् कि भविष्य अन्न मंत्रं भवति अन्नं मय्यन्नं मे देहि अन्नाधिपतये मम अन्नं दापय त्रिथा स्वाहा और मह्यन्नम मह्यम अन्नम मेधेहि अन्नाधिपतये ममान्नम दापय स्वाहा अन्नाधिपति मंत्र। और यस्मिन् यदि भूदेवी और ग्लौं बीजम श्री बीजम ग्लौं बीजम यदि अधिकम युज्यते तर्हि अन्नाधिपति मंत्रः तत्र श्री अन्नाधिपति मंत्रः भविष्यति। अनेन अंग जप करांगन्यास इत्यादीनां निरूपणं जातं। तो अस्य षडङ्गन्यासः अन्नं मह्यं हृदयाय नमः अन्नं देहि हृदये स्वाहा अन्नाधिपतये शिखाय भोज ममान्नं दापय कवचाय ओम स्वाहास्त्राय फट्। अथवा ग्लामन्याय ये वैकल्पिकेन श्री और रमा बीजाभ्यां यत् न्यासादिकं क्रियते तत् वैकल्पिकं वर्तते। अत्राधिपति ध्यानं तत्र ध्यानं पठितम् अस्माभिः मंत्री संचिन्त्य यानो जपति दिनमुखे संपदेन्नस्य मंत्रम संपदेन्नस्य अन्न संपत्ति इत्यादि मंत्रम श्वभूते प्रातः काले उत्थाय जपादिकम। तो प्रातः काले उत्थाय नमो शयन तलात् उत्थाय एव नहीं शयन कला स्थलात् उत्थाय कृत आनिका आहनिकादिकं संध्यावंदनादिकं समापय्य तदनन्तरम अस्य अन्नाधिपति मंत्रस्य साधना क्रिया। त्रिधा वैष्णवादीनाम् अन्नाधिपति मंत्रस्य साधना भवति एवं एव शैव शाक्तानाम् और एतेषां शाक्तानां स्मार्तानां च स्मार्तानां भवति अन्नपूर्णा मंत्रस्य उद्धारः। तो ये अभिलषितमन्नम् एकः भवति और अन्नपूर्णे मह्यं अन्नं देहि स्वाहा द्वितीयं भवति तृतीयं भवति। प्रथमः अन्नपूर्णा मंत्रः नत्यादि भगवत्यन्ते नतिः नमः भगवती भगवत्यन्ते नमो भगवती माहेश्वरी अत्र संबुद्ध्यन्तं वर्तते ह्रस्वं नमो भगवती माहेश्वरी पदं वदेत् नमो भगवती माहेश्वरी अन्नपूर्णे अग्निजायां तो स्वाहा मंत्रो अन्नप्रद संज्ञकः। अस्य अन्नपूर्णा मंत्रस्य नाम भवति अन्नप्रद मंत्र। मंत्रः किं भवति अन्नपूर्णा मंत्रम् उत्थरति नत्यादि अन्नपूर्णाया ह्रीं बीजं स्वाहा शक्ति ब्रह्मा ऋषिः अनुष्टुप्छन्दः माहेश्वरी देवता शाक्ति पीठे पूजा अंग ब्रह्माणि इंद्र वज्रादिभिः आवर्ण पूजा। मंत्रम अन्न मंत्रम भवति अन्नपूर्णा मंत्रम नमो भगवती माहेश्वरी अन्नपूर्णे स्वाहा। अस्मिन् पूर्वं प्रणवः नास्ति। और माया विहित षडंगो दिनमुखे तत्र ह्रीं इति कृते सति माया बीजं पूर्वं यस्य भवति अपरः मंत्रः। माया विहित षडंगो दिनमुखे मायया षडंगः किं राम ह्रीं ह्रूम हरैं हरौम हरः इति कराङ्गुल्यादिन्यासः राम ह्रीं ह्रूम इति हृदय शिरः शिखा कवच नेत्र अस्त्रादिन्यासः। तदानीं मंत्रः भवति ठद्वयम् अन्नपूर्णा मंत्रे यदि हृल्लेखया न्यासः क्रियते तो प्रथमावरणे अंगमंत्र द्वितीयावरणे ब्राह्मी माहेश्वरी कौमारी वैष्णवी वाराही ऐन्द्री चामुंडा महालक्ष्मी तृतीयावरणे इंद्र अग्नि यम निरति वरुण वायु सोम ईशान चतुर्थावरणे तो वज्र शक्ति खड्ग और दंड पाशांकुश गदा त्रिशूल चक्र पद्म पद्म चक्र एतेषां 10 दिक्पालानां 10 आयुधानां पूजनं। तो एवं यंत्रं विभाव्य सरलं वर्तते हृल्लेखादिविन्यासं कृत्वा प्रतिदिनं किं भवति जप्यः 16,000 अस्य जपेन मंत्रसिद्धिर्भवति अर्थात अभिलषितं मन्नं प्राप्यते। अभिलषितं मन्नम् अनेन प्राप्यते। प्रोक्तो जपावसाने सकृदेर्नैरदशांशको होमः। तो जपकाले अन्नपूर्णाया ध्यानम् एवं रुद्रताण्डवावलोकनलोलां भद्रवक्त्रनयनं भवकान्ताम् अन्नदाननिरतां जननीं तां संस्मरन् जपतु चित्रविचित्रदुकूलां धारयति अन्नदाननिरतां ब्रह्माण्ड भाण्डोदरी ब्रह्माण्डस्य
ब्रह्मांडम यस्य भाण्डे स्थापितं तादृशीं भगवतीं रुद्रतांडव विलोकन लोलाम। रुद्रः यदि एवं आख्यायिका वर्तते, भगवान विश्वनाथ अन्नपूर्णायाः प्रांगणे नृत्यं करोति, तेन नृत्येन प्रसन्ना भगवती रुद्राय भगवते अन्नं प्रयच्छति, भोजनं ददाति। रुद्रतांडव विलोकन लोलाम भक्तवक्त्र नयनाम भवकांताम अन्नदान निरदाम जननीं ताम संस्मरन् जपतु चित्रदुकूलाम। वैश्रवण पक्वाश पिंगल विविधौ तथैव वित्तेषः सकुबेरः स्वाहान्ताभ्यारितयः समीरिता मंत्रा। वैश्रवणः कुबेरः, पक्वाशः पक्वाशः पिंगल विविधौ, पक्वाशः वैश्रवणः पक्वाशः पिंगलः विविधः वित्तेषः कुबेरः। येषामन्ते येषामन्ते स्वाहा इति पदं प्रयुज्य कुबेर मंत्राः भवन्ति। अच्छा, ये अन्नाधिपति मंत्रः अन्नपूर्णा मंत्रम् उल्लिख्य इदानीं कुबेर मंत्रस्य उल्लेखः भवति। तो व्याहृति पूर्वकम् अर्थात भूर्भुवस्वः वैश्रवणाय स्वाहा, भूर्भुवस्वः पक्वाशाय स्वाहा, भूर्भुवस्वः पिंगलाय स्वाहा, भूर्भुवस्वः विविधाय स्वाहा, भूर्भुवस्वः वित्तेषाय स्वाहा, भूर्भुवस्वः कुबेराय स्वाहा। एवं षडवयवः भवति वैश्रवण मंत्रः। तो बहुस्वाहा भुवस्वाहा स्वाहा स्वाहा भुवस्वाहा एभ्यः मिलित्वा आहत्य 10 वैश्रवण मंत्राः अर्थात कुबेर मंत्राः भवन्ति। तो कोई एनम अस्य मंत्रस्य साधकेन कुबेरस्य ध्यानं कथं करणीयम्? वित्तेशस्यान्तराले दशवटसमितः सर्पिसिक्त सर्पिषा कथा विवक्ता। वित्ते अंतराले द्रव्य प्राप्त्यर्थम विश्वदेव बलिवैश्वदेव यज्ञं विधाय तदनन्तरम् उपर्युक्त दशमन्त्रेभ्यः अथवा केवलं वित्तेशाय स्वाहा अनेन मंत्रेण पटवृक्षस्य 10 समितिभिः होमं कुर्यात्। वित्तेशाय स्वाहा इत्यनेन हवनानन्तरं हस्ते सुवर्णघटं और करंडमात्रम आदाय तुंदिलम स्वर्णदेहावम विविध रत्नादिभिः दीप्तिमानं रक्तकमल नवनिधिभ्यः प्रकाशित रत्न निर्मित आसने वटवृक्षाधः समीचीनं धनपति कुबेरः ध्यायेत। इदानीं कुबेराय किम् आसीत्, कुबेर वित्तेशाय स्वाहा अस्य जपः क्रियते, होमः क्रियते, तदानीम् एवं विधः कुबेरः ध्यायते। हेमाभाः रत्नदीपो दरकमलनिधे द्योतितो रत्नपीठे ध्येयो न्यग्रोधमूर्ति मूले। न्यग्रोधः गूलर्भवति, अश्वत्थः वा बटवृक्षमूले। अच्छा, औदुम्बरः भवति गूलरः। न्यग्रोधः बटवृक्षमूले हुतभुजि विदुषा वैश्वदेवावसाने। एवं भगवतः वित्तेशं वैश्वदेवं विधाय तदनन्तरं वित्तेशस्य कुबेरस्य एवं विधं ध्यानं कुर्वाणः वित्तेशाय स्वाहा इति मन्त्रं जपेत्। अनेनैव होमादिकं कुर्यात्। मन्त्रे रेतिर्घृतयुतपायस होमोऽपि मन्त्रिणां विहितः। लक्ष्मीः सकृतैश्च तिलैर् बिल्वसमित् होममतस्तथैव फलम्। यथा घृतपायस होम इत्यादीनां यत् फलं भवति तदैव घृत बिल्व तिल समित् होमादिभिः अनुरूपं फलं भवति। तो तत्तत् अत्र हवन सामग्री इत्यत्र होमद्रव्ये विवक्षा वर्तते। मंत्रमूर्तिं दर्शयति दुग्धाब्धौ इति उपरि अस्य उल्लेखः आगतः। भयाभारेन्दुयुक्सैव विबिन्दुर्बृहस्पताक्षरे बालिस्थान बालिस्थयोनिनत्यन्तो वसुवर्णो मनुर्मतः। वसुसाहस्रजा पश्चात् तावदशतहुतो मतः होमः सर्पिष्मतान्नेन बीजेनाङ्गतीयाम। इदानीं वसुसाहस्रजपः बृहस्पति मंत्रस्य उत्थानः वर्तते। बृहस्पतिः यथा वैदिकः किं भवति, बृहस्पति अतिदर्यो अर्हाद्युमत्
बृहस्पति अतिदर्यो किं वर्तते दिवाकर जी? बृहस्पति अतिदर्यो अनाद्युमत् विभाति कतुमज्जनेषु यदि दयच्छवसर्च प्रजासु तदस्मासु द्रविणं जोधेहि चित्रम्। ये वैदिकानां मंत्रः एवं भवति। आगमिके तांत्रिके भवति आदौ भया भारेन्दुयुक् भया बकारः भारः ऋकारः इंदुः अनुस्वारः वर्णं ब्रीम् अर्थात बकार अधस्तात् रीकारः उपरि अनुस्वारः एवं भवति ब्रीङ् तेनैव वर्णेन बिन्दुरहित ब्री हस्पतवर्णम् भया भारेन्दुयुक्सैव बिबिन्दुर्हस्पताक्षरैः बालिश्च योनि नत्यन्तो वसुवर्णो मनुर्मतः। तो बालिस्थः बालिर्यकारः एकारः त्रिकोणः ये और नति अर्थात बम बृहस्पतये नमः इति अष्टान्न बृहस्पति मंत्रः वर्तते। बृहस्पति मंत्रस्य ब्रह्मा ऋषि अनुच्छन्द बृहस्पतिर्देवता ब्रीं बीजम् और नमः शक्ति। अब जपः वसुसाहस्र जाप अष्टसहस्र जपेन तावत् शतहुतो मंत्रः होमः सर्पिषमतान्नेन होमेन घृतादिभिः अन्नेन बीजेन अस्य मंत्रस्य अंगक्रिया क्रियते। बृहस्पतेः ध्यानं किम्? ध्यायन्नासीनोऽप्यापण भविष्यत् संख्यं संविशत् एक भीता पुष्पैः ध्यानं को वर्तते। रत्नस्वर्णांशुकादीन् निजकरकमला दक्षिणादाकिरन्तम्। ये निज रत्न स्वहस्तेन करकमलेन दक्षिणात् दक्षहस्तेन रत्न स्वर्ण अंशुकादीनि भक्तानां प्रति तत्र वितरन्ति किरन्तं निक्षिपति भक्तानाम् उपरि। वासो राशौ निधाय वासो वसौ अष्टौ वासौ वासो रासा वासः आपणस्थानादौ रत्नराशिः पार्श्वे संस्थाप्य कौशेयवस्त्रेभ्यः सुशोभितम् अर्थात दक्षहस्तेन उपासकानां कृते ये उपासकानां कृते अन्न वस्त्र धन धान्य और सुवर्ण रजतादीन् किरन्तं देवगुरुं बृहस्पतिं ध्यायेत। तेन भीतालता ये लज्जालुका अर्थात छुई मुई इति अनया घृतसिक्तेन भीतलता पुष्पेण 20 पुष्पेभ्यः प्रतिदिनं दिनत्रयं यावत् होमः कृते सति भगवान् किं नाम भगवान् बृहस्पतिः अभीष्टं वितरति अभीष्टं फलति। इदानीं शुक्रमन्त्रं पठ्यतां जी। शुक्रासि शुक्लपुष्पैर्हुतभुजिगोषः सप्ततो अप्येकविंशद्वारं होतव्यनेशो अप्येतिथित कुसुमालेपनो वामदोषणा वासो रत्नानिकातः परमपि सरतं साधकाय प्रयच्छन् ध्यातो व्याख्यानमुद्रा कलितवरकत्वापरालिल्लपारादे रक्तो हिमो दण्डी वेदान्तो कौविदाहका कायन्ते लपिरप्यस्तवर्णो वैयासिको मनुः। शुक्रवंशे ब्रह्म ऋषिः विराट शुक्रादि ऋषयादय ब्रह्म विराट शुक्रादयः ऋषयः ओम बीजं स्वाहा शक्तिः बीजेन शुक्रमन्त्रस्य बीजं किम्? शुक्रमन्त्रस्य ब्रीं बीजं तु बृहस्पतेः भवति शुं भविष्यति शुक्रमन्त्रं। गुणशः सप्तशो एकविंशद्वारम्। शुक्रमंत्रम बकार यकारयोर्मध्ये स्त्रं देहि शुक्रा शुक्रमंत्रस्य आराधनया वासांसि प्राप्यते। स्वं मे देहि शुक्राक्षरद्विषः स्वाहा अर्थात शुक्रम वस्त्रं मे देहि शुक्राय स्वाहा एवं मंत्रम भवति शुक्रमंत्रस्य। वयोरन्तराश्रम मे देहि शुक्राक्षराद्विषः मंत्रो युतजपः सर्वैः सहस्र हवन क्रियः। तो वस्त्रम में देहि शुक्राय स्वाहा एवं भवति शुक्रमन्त्रः।
ध्यान जप हवनम शुक्रास्ये शुक्लपुष्पैर्हुतभुजगुणशः शुक्रास्यः अर्थात शुक्रास्यः शुक्रास्ये शुक्रम शुक्रमुखम शुक्रास्य इत्यस्य शुक्रास्यः शुक्रम ध्यायमानः गुणशः सप्तशोऽपि एकविंशतिद्वारं तत्र गुणशः एकविंशद्वार होमः मालती मल्लिका जातिभिः सप्तशः एकविंश होमः पंकज कुमुद कल्हार कुंदमंदार नल्यावर्त सेवंतिका दिभिः मिश्र होम जपे द्विचत्वारिंशत् आहुति संख्याः द्विचत्वारिंशत् आहुति अग्निश्र होम मध्ये द्वादशाधिक द्विशत संख्या आहुतयः। यदि जब होम तर्पणादिकं क्रियते तो तर्हि द्विचत्वारिंशत् आहुतयः यत्र केवलं होममात्रं क्रियते तत्र दशाधिक द्विशत संख्या आहुतयः दीयन्ते। अनेन एकविंशतिवारं श्वेतपुष्पेभ्यः होमः क्रियते। शुक्रस्य श्वेतवर्ण व्याख्यानमुद्रा कलितगर्गरः वामदोष्णा वासो रत्नानि यथा गुरुः दक्षरत्नेन वासरत्न इत्यादीनि कार्तस्वरः सुवर्ण रजत इत्यादीन् दक्षहस्तेन ददाति तथैव शुक्राचार्यः वामहस्तेन ददाति। असितकुसुमालेपः आपणालिन्दसंस्थः आपणे हट्ट आपण इत्यादिषु संस्थितः आपणालिन्दसंस्थः एषः ध्यातः स्यात् शुक्रास्ये उत शुक्रास्ये शुक्र वेदिकायां शुक्र श्वेतवर्ण विभूषित श्वेत आलेपनादिभिः सुशोभिते आलिंद वेदिकायाम् उपस्थितम् एवं विधम शुक्रम ध्यायन् भगवान शुक्रम ध्यायन् शुक्रवासरे शुक्रास्ये शुक्रवासरे दिन त्रि यावत् सप्त दिनं यावत् श्वेतपुष्पेभ्यः एकविंशतिवारं हुते सति होमै कृते सति भगवान् शुक्रः प्रसीदति। शुक्रः भगवान् तेन अन्नवस्त्रादीनां बहु प्राप्तिर्भवति। इदानीं वेदव्यासमन्त्रोद्धारः राजेरस्थो हि पोदण्डी वेदान्ते सौविदाहकः सायान्ते नतिरप्यष्ट वर्णो वैयासिको मनोः। राजः व परा एरः य दंडी अनुस्वारः बाला अहिपः आ और आम व्याम तदनंतरम वेद आम व्याम वेद व्यासाय आम व्याम वेद व्यासाय नमः ये भवति वेद व्यास मंत्रः। व्यास मुनि प्राता आवीतं विमलधियमं बोध रुचिरम रुचिरद्युतिं व्याख्या मुद्रा कलन विलसत् दक्षिणधरम परम जानौ कृत्वा दृढ़कलित कक्षैक विवरम समासीनं व्यासं स्मरत निरतं पुण्यचरितम्। तो व्याम तत्र व्यासस्य व्याम वेदव्यासाय नमः अस्य मंत्रस्य एवं विधम मुनिः इत्यादि परिवीतं भगवन्तं वेदव्यासं ध्यायन् जपं कुर्यात् अस्य जपस्य फलं भवति निरुपम कविता प्रज्ञा व्याख्या श्री संपदावहो मंत्रः। सहस्रजपेन दशांशपायस आजित्य होमादिभिः कविता काव्यशक्तिः स्फुरति और अस्य जपेन प्रज्ञा परिष्क्रियते व्याख्यातृत्वं भवति। श्री धनीं धनं प्राप्यते संपदिः संपत् प्राप्यते। अस्य व्याम वेदव्यासाय नमः इत्यनेन मंत्रेण अस्य मंत्रस्य अनुष्ठानेन। तो करणचरण पार्श मूलद्यो लोम हरिर ये द्वितीय मंत्रम आसीत। तुम बीजम ह्रीम शक्ति और ये दुर्गाया अश्वारूढ़ा मनुः अश्वारूढ़ा और शत्रुजयाय यद् भगवत्याः दुर्गाम्बिकायाः मनुः तस्य उत्थारः अस्य प्रयोगविधिः और अस्य फलं श्वः कथयिष्यामः।
ओम नमो हम पदार्थाय लोकानां सिद्धि हेतवे सच्चिदानंद रूपाय शिवाय परमात्मने ओम नमः शिवाय सततम पंचकृत्य विधायिने चिदानंद घन स्वात्म परमार्थावभासिने। चलिए नारायण आचार्य नारायण। हाँ कीजिए शैथिल्यम भविष्य नारायण नमस्कार। नारायण नारायण। अच्छा